भवेत्, परन्तु अद्य पर्यन्तं सामान्यतः केवलं बौद्धिक विकासम् इति अधिकृत्य एव अस्माकं प्रश्नपत्राणि आसन्। इदं वयं जानीमः यत् अन्ये पक्षाः सामान्यतः उपेक्षिताः आसन्। अतएव चिन्तितमस्ति अधुना एते पक्षाः उपेक्षणीयाः न भवेयुः। अतः अस्माकं शिक्षा प्रक्रिया यथा वर्तते मूल्यांकनम् अपि तद् अनुगुणं भवेत्। वस्तुतः मूल्यांकनं यदि वयं कथयामः तदा मूल्यांकनं केषाम् अस्य विषये अपि वयं चर्चां करिष्यामः। पूर्वं वयं पश्यामः भाषासन्दर्भे शिक्षा प्रक्रिया का अस्ति, कीदृशी अस्ति। अहम् अत्र किञ्चित् दर्शयामि। पश्यतु, शिक्षण प्रक्रिया यदा वयं कथयामः तत्र सामान्यतः अस्माकं कक्षासु प्रश्नं भवति, अर्थात् अध्यापकः भवति, छात्रः भवति, अस्माकं पाठ्यक्रम रूपेण सन्देशः भवति, माध्यमः। यथा अधुना दूरदर्शनम् अस्माकं माध्यमस्ति, इदं पट्टमपि अस्माकं माध्यमस्ति, मम वाणी अपि माध्यमरूपेण कार्यं करोति। यदि अहं वदामि छात्राः शृण्वन्ति तदा केवलं प्रेषणम् अस्ति, अर्थात् एषः पक्षः सक्रियः अस्ति, छात्रपक्षः निष्क्रियः अस्ति। परन्तु वयं जानीमः शिक्षणं कस्य कृते अस्ति? शिक्षणं तु छात्राणां कृते अस्ति। अतः ते अपि सक्रियाः भवेयुः। अतः वयं कथयामः प्रेषणं न सम्प्रेषणं भवेत्। सम्प्रेषणे किं भविष्यति? तदा प्रक्रिया एतादृशी भविष्यति। अधुना अध्यापकः कथयति, छात्रः शृणोति, परन्तु छात्रः अपि वक्ता भवति, अध्यापकः अपि श्रवणं करोति। अतएव कक्षायां वार्तालाप रूपेण संपूर्ण अस्माकं शिक्षा प्रक्रिया प्रयुज्यते। तदा अध्यापकाः अपि सक्रियाः सन्ति, छात्राः अपि सक्रियाः सन्ति। अधुनैव महोदया तत् उक्तम् आसीत्, यदि भवद्भिः समीपे प्रश्नाः सन्ति पृच्छन्तु। किमर्थं? केवलं यदि अहं वदिष्यामि भवन्तः श्रवणं कुर्वन्ति, ग्रहणं कुर्वन्ति, परन्तु यदा भवतां प्रश्नाः भविष्यन्ति निश्चित रूपेण भवन्तः अपि सक्रियाः भविष्यन्ति। अहम् उत्तराणि दास्यामि, अहं केवलं प्रश्नान् न करिष्यामि। यदा छात्राः प्रश्नानां निर्माणं कुर्वन्ति तदैव वयं चिन्तयामः छात्राः सम्यक् रूपेण श्रवणं कुर्वन्ति। अतएव यदा कदा कथयामि छात्राणाम् उत्तराणि तेषाम् अवबोधनस्य प्रतीकं न, अपितु यदा प्रश्नानां निर्माणं क्रियते, जब बच्चे प्रश्न करते हैं, मैं समझता हूं तभी बच्चों की समझ की कसौटी हमारे समक्ष आती है। प्रश्न वही करते हैं, तभी करते हैं जब बात कभी स्पष्ट नहीं होती, अर्थात वे ध्यान से सुन रहे हैं। अतः शिक्षण प्रक्रियायाम् आवश्यकम् अस्ति प्रश्नः तत्र भवेयुः। वयम् इदमपि कथयामः, प्रायः शिक्षण प्रक्रियायाः चत्वारि प्रमुख अंगरूपेण तत्त्वानि सन्ति। अस्माकं प्रथम तत्व भवति तत्र पूर्व ज्ञानम अथवा प्रवेश व्यवहार, अर्थात यस्मिन् विषये अहं चर्चां करोमि छात्राः तस्मिन् विषये किं जानन्ति, अथवा मैं जिस प्रकार के परिवेश में हूं क्या वो परिवेश विद्यार्थियों के लिए अवबोधन के लिए उपयुक्त है अथवा नहीं। अतः यदि इसका पता चल जाता है तो निश्चित रूप से कोई भी शिक्षक अपनी शिक्षण प्रक्रिया को एक अच्छी दिशा दे सकता है। अतएव इदं महत्वपूर्णं वर्तते अध्यापकाय अपि छात्रेभ्यः अपि
अध्यापकस्य ज्ञानं कीदृशमस्ति, अध्यापकः विषयं सम्यक् रूपेण जानाति न वा, छात्राः विषयं सम्यक् रूपेण जानन्ति न वा, तेषाम् आवश्यकता का अस्ति, अतः पूर्व ज्ञानस्य आवश्यकता वर्तते। अस्य पश्चात् अग्रिमः बिन्दुः तत् भवति व्यावहारिक उद्देश्यानि। ध्यान दीजिएगा, मैंने उद्देश्यानि नहीं कहा, अहम उद्देश्यानि इति न उक्तवान, अहम कथयम व्यावहारिक उद्देश्यानि। व्यावहारिक उद्देश्य क्यों, हम एक उदाहरण द्वारा समझने का प्रयास करते हैं। अहम प्रायः जानामि, बालकाः जानन्ति यत् श इति वर्णस्य उच्चारण स्थानं मूर्धा अस्ति। श का उच्चारण स्थान मूर्धा है। वे सैद्धांतिक रूप से जानते हैं, परंतु उनका उच्चारण उस प्रकार से नहीं हो पाता। वे जानते हैं श का उच्चारण स्थान तालु है, लेकिन उच्चारण नहीं हो पाता। ते जानन्ति श इति वर्णस्य उच्चारण स्थानं मूर्धा अस्ति, श वर्णस्य उच्चारण स्थानं तालु अस्ति, स वर्णस्य उच्चारण स्थानं दन्तः, परंतु उच्चारणे ते तादृशं व्यवहारं न प्रदर्शयन्ति। तो उनका सैद्धांतिक ज्ञान तो है, लेकिन उनका व्यवहारिक रूप नहीं है, और अधिगम तब तक नहीं माना जा सकता जब तक व्यवहार में वो दिखाई न दे। तावत पर्यंतम अधिगमनम न मन्यते यावत पर्यंतम अस्माकं व्यवहारे अपि भवेत्। इसीलिए व्यापक और सतत मूल्यांकन की आवश्यकता पड़ी। सभी जानते हैं ईमानदारी का क्या महत्व है, लेकिन क्या उसे जीवन में बच्चे अपना पा रहे हैं या नहीं। इसलिए यहाँ मैं एक बात कहूंगी, अभी तक जो हमारी ये प्रक्रिया थी, जो इस हमारे एग्जाम की प्रक्रिया थी, हमारी परीक्षा की जो प्रक्रिया थी, रटन प्रक्रिया पर ही आधारित थी। छात्र एमए तक कक्षाओं में जाने के बाद भी वो एक भी पंक्ति संस्कृत भाषायां लिखितुं समर्था न भवन्ति। एषा दोषा अस्माकं परीक्षा पद्धत्यामेव अस्ति, तर्हि छात्राः किमपि लिखितुं न समर्था अस्ति।